संस्कृत भाषा मम प्रिय भाषा अस्ति। संस्कृत भाषा विश्वस्य प्राचीनतमा भाषा अस्ति। सर्वभाषासु सा श्रेष्ठतमा। संस्कृत भाषा देवभाषा इति मन्यते। सा सर्वभाषाणां जननी। सा अतीव सरला सरसा सुबोधा च। संस्कृतभाषायां विपुलं साहित्यं वर्तते। भारतीयसंस्कृतेः मुख्य आधारः संस्कृतभाषा अस्ति। सर्वेषु प्रदेशेषु जनाः संस्कृतभाषा सन्मानयन्ति। संस्कृतभाषा भारतदेशस्य ऐक्यं साधयति। अस्माकं ऋषयः अपि संस्कृतभाषायाम् एव वदन्ति स्म। संस्कृतभाषायाः स्वरूपं सर्वथा वैज्ञानिकम् अस्ति। अस्य व्याकरणं युक्त्याधारितम् अस्ति। भारतस्य गौरवस्य रक्षणायै अस्माभिः एतस्य भाषयाः प्रचारः करणीयः।